ஓம் குரு யோ நம இன்றைய இறைய முதத்திலே நாம் பார்க்க இருக்கும் ஸ்தோத்திரம் பவிஷ்யோத்தர புராணத்திலே கிருஷ்ணர் அர்ஜுனனுக்கு உபதேசம் செய்த சூரிய மண்டல ஸ்தோத்திரத்தைத்தான் இப்பொழுது நாம் பார்க்க இருக்கிறோம் இதனை பாராயணம் செய்வதால் நமது அனைத்துவித பாபங்களும் நீங்கும் மேலும் கொடிய நோய்கள் விலகும் மற்றும் சகலவிதமான சௌபாகியங்களும் உண்டாகும் வாருங்கள் இப்போது அந்த ஸ்தோத்திரத்தை பார்ப்போம் வித்ரே ஜகதேக சக்ஷுஷே ஜகத் பிரசூதிஸ்தி நாசகேதவே திரயிமயத்ரகுணாத்மதாரினே विरिञ्चिनारायणशङ्करात्मने नमोऽस्तु सूर्याय सहस्ररश्मये सहस्रशाकान्वितसंभवात्मने सहस्रयोगोद्भवभावभागिने सहस्रसङ्ख्यायुगधारिणे नमः यन्मण्डलं दीप्तिकरं विशालं रत्नप्रभं तीव्रमनाधिरूपं दारिद्र्यदुःखक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं देवगणैः सुपूजितं विप्रैः सुतं भावनमुक्तिकोविदम् तं देवदेवं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं ज्ञानघनं त्वगम्यं त्रैलोक्यपूज्यं त्रिपुणात्मरूपं समस्ततेजोमयदिव्यरूपं पुनातु मां तत्सवितुर्वरेण्यम् यन्मण्डलं गूढमतिप्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत्सर्वपापक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं व्यादिविनाशदक्षं यदृयजुःसामसुसम्प्रगीतं ये प्रकाशितं येन च भूर्भुवस्वः पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं वेदविदो वदन्ति गायन्ति यश्चारणसिद्धसङ्घाः यद्योगिनो योगजुषां च सङ्घाः पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं सर्वजनैश्च पूजितम् ज्योतिश्च कुर्यादिगमर्त्यलोके यत्कालकालाद्यमनाधिरूपं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं विष्णुचतुर्मुखाख्यं यदक्षरं पापहरं जनानां यत्कालकल्पक्षयकारणं च पुनातु मां तत्स वितुर्वरेण्यं यन्मण्डलं विश्वसृचं प्रसिद्धम् उत्पत्तिरक्षा प्रलयप्रगल्भम् यस्मिन् जगत् संहरते किलं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं सर्वगतस्य विष्णोः आत्मा परं सूक्ष्मान्तरैर्योगपथानुगम्यम् पुनातु मां तत्सवितुर्वरेण्यम् यन्मण्डलम् वेदविदो वदन्ति गायन्ति यश्चारणसिद्धशङ्काः यन्मण्डलम् वेदवितस्मरन्ति पुनातु मां तत्सवितुर्वरेण्यम् यन्मण्डलम् वेदविदोपकीतम् यद्योगिनम् योगपथानुगम्यम् तत्सर्ववेद्यं प्रणमामि सूर्यम् पुनातु मां तत्सवितुर्वरेण्यम् सूर्यमण्डलसुस्तोत्रम् यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सूर्यलोके महीयते इति श्रीभविष्योत्तरपुराणे श्रीकृष्णार्जुनसंवादे श्रीसूर्यमण्डलस्तोत्रम् सम्पूर्णम्